अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च. Bewildered by many a fancy enmeshed in the snare of delusion, addicted to the gratification of lust, they fall into foul hell. ಹೀಗೆ ಅವಿವೇಕವನ್ನು ಹೊಂದಿರುವವರಾಗಿ ಅನೇಕ ವಿಧವಾದ ಸಂಕಲ್ಪಗಳಿಂದ ಬಗೆ ಬಗೆಯಾಗಿ ಭ್ರಾಂತಿಯನ್ನು ಹೊಂದಿ ಅವಿವೇಕದ ಬಲೆಯಲ್ಲಿ ಸಿಕ್ಕಿಬಿದ್ದು ವಿಷಯ ಭೋಗಗಳಲ್ಲಿಯೇ ಹೆಚ್ಚಿನ ಆಸಕ್ತಿಯುಳ್ಳವರಾಗಿ ಹೊಲಸಿನ ನರಕದಲ್ಲಿ ಬೀಳುವರು. ಅನೇಕ ಚಿತ್ತ ವಿಭ್ರಾಂತಾಃ ಅನೇಕ ಚಿತ್ತ ವಿಭ್ರಾಂತಾಃ ಅನೇಕ ಚಿತ್ತ ವಿಭ್ರಾಂತಾಃ ಮೋಹಜಾಲ ಸಮಾವೃತಾಃ मोहजाल समावृताः मोहजाल समावृताः अनेकचित्त विभ्रान्ताः मोहजाल समावृताः अनेकचित्त विभ्रान्ताः मोहजाल समावृताः अनेकचित्त विभ्रान्ताः मोहजाल समावृताः प्रसक्ताः कामभोगेषु प्रसक्ताः कामभोगेषु प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च पतन्ति नरकेषु च पतन्ति नरकेषु च प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च अनेकचित्त विभ्रान्ताः मोहजाल समावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च अनेकचित्त विभ्रान्ताः मोहजाल समावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च अनेकचित्त विभ्रान्ताः मोहजाल समावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ. ದಯವಿಟ್ಟು ತಪ್ಪದೆ ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ, ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ. ಮತ್ತೊಮ್ಮೆ ಪುನಃ ಧನ್ಯವಾದಗಳು. ನಮಸ್ಕಾರ.